ओम श्री गणेशाय नमः। ओम श्री हनुमते नमः। अथ श्री हनुमतस्तोत्रम्। ओम गोष्पदीकृतवारीसं मस्कीकृतराक्षसं रामायण महामाला रत्नं वन्दे नीलात्मजम्। अंजनानंदनं वीरं जानकी शोकनाशनम् कपीसमक्ष्यहन्तारं वन्दे लङ्काभयङ्करम्। महाव्याकरणाम्भोधि मन्थमानसमन्दरम् कवयन्तं रामकीर्त्यां च हनुमन्तमुपास्महे। उल्लङ्घ्य सिन्धोः सलिलं सलीलं यः शोकवह्निं जनकात्मजायाः आदाय तेनेव ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयम्। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहं पारिजाततरुमूलवासिनं भावयामि पवमाननन्दनं। यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिर्नमत राक्षसान्तकम्। मारुतिर्नमत राक्षसान्तकम्। ओम श्री हनुमते नमः। इति श्री हनुमतस्तोत्रम्। श्रीरामचन्द्राय नमः। अथ श्री रामाष्टकम्। ॐ भजे विशेषसुन्दरं समस्तपापखण्डनं स्वभक्तचित्तरञ्जनं सदैव राममद्वयं। जटाकलापशोभितं समस्तपापनाशनं स्वभक्तभीतिभञ्जनं भजेह राममद्वयम्। निजस्वरूपबोधकं कृपाकरं भवापहं समं शिवं निरञ्जनं भजेह राममद्वयम्। सह प्रपञ्चकल्पितं यनामरूपवास्तवं निराकृतिं निरामयं भजेह राममद्वयम्। निष्प्रपञ्च निर्विकल्प निर्मलं निरामयं चिदेकरूपसन्ततं भजेह राममद्वयम्। भवाब्धिपोतरूपकम् अशेषदेहकल्पितं गुणाकरं कृपाकरं भजेह राममद्वयम्। महासुवाक्यबोधकैर्विराजमानवाक्पदैः परं ब्रह्मव्यापकं भजेह राममद्वयम्। शिवप्रदं सुखप्रदं भवच्छिदं भ्रमापहं विराजमानदैशिकं भजेह राममद्वयम्। रामाष्टकं पठति यः सुकरं सुपुण्यं व्यासेन भासितमिदं शृणुते मनुष्यः। विद्यां श्रियं विपुलसौख्यमनन्तकीर्तिं सम्प्राप्य देहविलये लभते च मोक्षम्। इति श्री व्यासविरचितं रामाष्टकम्।
ॐ श्री भौमाय नमः। अथ श्री मङ्गलकवचम्। ॐ अङ्गारकः शिरो रक्षेन् मुखं वैधरणीसुतः। स्रवौ रक्ताम्बरः पातु नेत्रे मे रक्तलोचनः। नासां शक्तिधरः पातु मुखं मे रक्तलोचनः। भुजौ मे रक्तमाली च हस्तौ शक्तिधरस्तथा। वक्षः पातु वराङ्गश्च हृदयं पातु रोहितः। कटिं मे ग्रहराजश्च मुखं चैव धरासुतः। जानुजङ्घे कुजः पातु पादौ भक्तप्रियः सदा। सर्वाण्यन्यानि चाङ्गानि रक्षेन्मे मेषवाहनः। य इदं कवचं दिव्यं सर्वशत्रुनिवारणं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदां सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं रोगबन्धविमोक्ष्यं च सत्यमेतन्न संशयः। रोगबन्धविमोक्ष्यं च सत्यमेतन्न संशयः। ॐ श्री भौमाय नमः। इति श्री मार्कण्डेयपुराणे मङ्गलकवचस्तोत्रम्। ॐ श्री हनुमते नमः। अथ श्री हनुमतस्तोत्रम्। ॐ गोष्पदीकृतवारीशं मशकीकृतराक्षसं रामायणमहामाला रत्नं वन्दे नीलात्मजम्। अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्ष्यहन्तारं वन्दे लङ्काभयङ्करम्। महाव्याकरणाम्भोधि मन्थमानसमन्दरं कवयन्तं रामकीर्त्यां च हनुमन्तमुपास्महे। उल्लङ्घ्य सिन्धोः सलिलं सलीलं यः शोकवह्निं जनकात्मजायाः आदाय तेनेव ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयम्। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहं पारिजाततरुमूलवासिनं भावयामि पवमाननन्दनं। यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिर्नमत राक्षसान्तकम्। मारुतिर्नमत राक्षसान्तकम्। ॐ श्री हनुमते नमः। इति श्री हनुमतस्तोत्रम्। श्रीरामचन्द्राय नमः। अथ श्री रामाष्टकम्। ॐ भजे विशेषसुन्दरं समस्तपापखण्डनं
स्वभक्तचित्तरञ्जनं सदैव राममद्वयं जटाकलापशोभितं समस्तपापनाशनं स्वभक्तभीतिभञ्जनं भजेह राममद्वयं निजस्वरूपबोधकं कृपाकरं भवापहं समं शिवं निरञ्जनं भजेह राममद्वयं सह प्रपञ्चकल्पितं यनामरूपवास्तवं निराकृतिं निरामयं भजेह राममद्वयं निष्प्रपञ्च निर्विकल्प निर्मलं निरामयं चिदेकरूपसन्ततं भजेह राममद्वयं भवाब्धिपोतरूपकम् अशेषदेहकल्पितं गुणाकरं कृपाकरं भजेह राममद्वयं महासुवाक्यबोधकैर्विराजमानवाक्पदैः परं ब्रह्मव्यापकं भजेह राममद्वयं शिवप्रदं सुखप्रदं भवच्छिदं भ्रमापहं विराजमानदैशिकं भजेह राममद्वयं रामाष्टकं पठति यः सुकरं सुपुण्यं व्यासेन भासितमिदं शृणुते मनुष्यः विद्यां श्रियं विपुलसौख्यमनन्तकीर्तिं सम्प्राप्य देहविलये लभते च मोक्षम् इति श्री व्यासविरचितं रामाष्टकम्। ॐ श्री भौमाय नमः। अथ श्री मंगलकवचम्। ॐ अंगारकः शिरो रक्षेन् मुखं वैधरणीसुतः स्रवौ रक्तांबरः पातु नेत्रे मे रक्तलोचनः नासां शक्तिधरः पातु मुखं मे रक्तलोचनः भुजौ मे रक्तमाली च हस्तौ शक्तिधरस्तथा वक्षः पातु वरांगश्च हृदयं पातु रोहितः कटिं मे ग्रहराजश्च मुखं चैव धरासुतः जानुजङ्घे कुजः पातु पादौ भक्तप्रियः सदा सर्वाण्यन्यानि चाङ्गानि रक्षेन्मे मेषवाहनः य इदं कवचं दिव्यं सर्वशत्रुनिवारणं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदां सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं रोगबन्धविमोक्ष्यं च सत्यमेतन्न संशयः रोगबन्धविमोक्ष्यं च सत्यमेतन्न संशयः। ॐ श्री भौमाय नमः। इति श्री मार्कण्डेयपुराणे मंगलकवचस्तोत्रम्। ॐ श्री हनुमते नमः। अथ श्री हनुमतस्तोत्रम्। ॐ गोष्पदीकृतवारीशं मशकीकृतराक्षसं रामायणमहामाला रत्नं वन्दे नीलात्मजम् अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्ष्यहन्तारं वन्दे लङ्काभयङ्करम् महाव्याकरणाम्भोधि मन्थमानसमन्दरम् कवयन्तं रामकीर्त्यां च हनुमन्तमुपास्महे।
उल्लङ्घ्य सिन्धोः सलिलं सलीलं यः शोकवह्निं जनकात्मजायाः आदाय तेनेव ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहं पारिजाततरुमूलवासिनं भावयामि पवमाननन्दनं यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिर्नमत राक्षसान्तकं मारुतिर्नमत राक्षसान्तकम् ॐ श्री हनुमते नमः इति श्री हनुमतस्तोत्रम् श्रीरामचन्द्राय नमः। अथ श्री रामाष्टकम् ॐ भजे विशेषसुन्दरं समस्तपापखण्डनं स्वभक्तचित्तरञ्जनं सदैव राममद्वयं जटाकलापशोभितं समस्तपापनाशनं स्वभक्तभीतिभञ्जनं भजेह राममद्वयं निजस्वरूपबोधकं कृपाकरं भवापहं समं शिवं निरञ्जनं भजेह राममद्वयं सह प्रपञ्चकल्पितं यनामरूपवास्तवं निराकृतिं निरामयं भजेह राममद्वयं निष्प्रपञ्च निर्विकल्प निर्मलं निरामयं चिदेकरूपसन्ततं भजेह राममद्वयं भवाब्धिपोतरूपकम् अशेषदेहकल्पितं गुणाकरं कृपाकरं भजेह राममद्वयं महासुवाक्यबोधकैर्विराजमानवाक्पदैः परं ब्रह्मव्यापकं भजेह राममद्वयं शिवप्रदं सुखप्रदं भवच्छिदं भ्रमापहं विराजमानदैशिकं भजेह राममद्वयं रामाष्टकं पठति यः सुकरं सुपुण्यं व्यासेन भासितमिदं शृणुते मनुष्यः विद्यां श्रियं विपुलसौख्यमनन्तकीर्तिं सम्प्राप्य देहविलये लभते च मोक्षम् इति श्री व्यासविरचितं रामाष्टकम्। ॐ श्री भौमाय नमः। अथ श्री मंगलकवचम्। ॐ अंगारकः शिरो रक्षेन् मुखं वैधरणीसुतः स्रवौ रक्तांबरः पातु नेत्रे मे रक्तलोचनः नासां शक्तिधरः पातु मुखं मे रक्तलोचनः भुजौ मे रक्तमाली च हस्तौ शक्तिधरस्तथा वक्षः पातु वरांगश्च हृदयं पातु रोहितः कटिं मे ग्रहराजश्च मुखं चैव धरासुतः जानुजङ्घे कुजः पातु पादौ भक्तप्रियः सदा सर्वाण्यन्यानि चाङ्गानि रक्षेन्मे मेषवाहनः य इदं कवचं दिव्यं सर्वशत्रुनिवारणं
भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदां सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं रोगबन्धविमोक्ष्यं च सत्यमेतन्न संशयः रोगबन्धविमोक्ष्यं च सत्यमेतन्न संशयः। ॐ श्री भौमाय नमः इति श्री मार्कण्डेयपुराणे मङ्गलकवचस्तोत्रम्। ॐ श्री हनुमते नमः। अथ श्री हनुमतस्तोत्रम्। ॐ गोष्पदीकृतवारीशं मस्कीकृतराक्षसं रामायणमहामाला रत्नं वन्दे नीलात्मजम् अञ्जनानन्दनं वीरं जानकीशोकनाशनम् कपीशमक्ष्यहन्तारं वन्दे लङ्काभयङ्करम् महाव्याकरणाम्भोधि मन्थमानसमन्दरम् कवयन्तं रामकीर्त्यां च हनुमन्तमुपास्महे। उल्लङ्घ्य सिन्धोः सलिलं सलीलं यः शोकवह्निं जनकात्मजायाः आदाय तेनेव ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहं पारिजाततरुमूलवासिनं भावयामि पवमाननन्दनं। यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिर्नमत राक्षसान्तकं मारुतिर्नमत राक्षसान्तकम्। ॐ श्री हनुमते नमः इति श्री हनुमतस्तोत्रम्। श्रीरामचन्द्राय नमः। अथ श्री रामाष्टकम्। ॐ भजे विशेषसुन्दरं समस्तपापखण्डनं स्वभक्तचित्तरञ्जनं सदैव राममद्वयं जटाकलापशोभितं समस्तपापनाशनं स्वभक्तभीतिभञ्जनं भजेह राममद्वयं निजस्वरूपबोधकं कृपाकरं भवापहं समं शिवं निरञ्जनं भजेह राममद्वयं सह प्रपञ्चकल्पितं यनामरूपवास्तवं निराकृतिं निरामयं भजेह राममद्वयं निष्प्रपञ्च निर्विकल्प निर्मलं निरामयं चिदेकरूपसन्ततं भजेह राममद्वयं भवाब्धिपोतरूपकम् अशेषदेहकल्पितं
गुणाकरं कृपाकरं भजेह राममद्वयम् महासुवाक्यबोधकैर्विराजमानवाक्पदैः परं ब्रह्मव्यापकं भजेह राममद्वयम् शिवप्रदं सुखप्रदं भवच्छिदं भ्रमापहम् विराजमानदैशिकं भजेह राममद्वयम् रामाष्टकं पठति यः सुकरं सुपुण्यं व्यासेन भासितमिदं शृणुते मनुष्यः विद्यां श्रियं विपुलसौख्यमनन्तकीर्तिं सम्प्राप्य देहविलये लभते च मोक्षम् इति श्री व्यासविरचितं रामाष्टकम्। ॐ श्री भौमाय नमः। अथ श्री मंगलकवचम्। ॐ अंगारकः शिरो रक्षेन् मुखं वैधरणीसुतः स्रवौ रक्तांबरः पातु नेत्रे मे रक्तलोचनः नासां शक्तिधरः पातु मुखं मे रक्तलोचनः भुजौ मे रक्तमाली च हस्तौ शक्तिधरस्तथा वक्षः पातु वरांगश्च हृदयं पातु रोहितः कटिं मे ग्रहराजश्च मुखं चैव धरासुतः जानुजङ्घे कुजः पातु पादौ भक्तप्रियः सदा सर्वाण्यन्यानि चाङ्गानि रक्षेन्मे मेषवाहनः य इदं कवचं दिव्यं सर्वशत्रुनिवारणं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदां सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं रोगबन्धविमोक्ष्यं च सत्यमेतन्न संशयः रोगबन्धविमोक्ष्यं च सत्यमेतन्न संशयः। ॐ श्री भौमाय नमः। इति श्री मार्कण्डेयपुराणे मंगलकवचस्तोत्रम्। ॐ श्री हनुमते नमः। अथ श्री हनुमतस्तोत्रम्। ॐ गोष्पदीकृतवारीसं मशकीकृतराक्षसं रामायण महामाला रत्नं वन्दे नीलात्मजम् अंजनानन्दनं वीरं जानकी शोकनाशनं कपीशमक्ष्यहन्तारं वन्दे लङ्काभयङ्करम् महाव्याकरणाम्भोधि मन्थमानसमन्दरं कवयन्तं रामकीर्त्यां च हनुमन्तमुपास्महे उल्लङ्घ्य सिन्धोः सलिलं सलीलं यः शोकवह्निं जनकात्मजायाः आदाय तेनेव ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहं पारिजाततरुमूलवासिनं भावयामि पवमाननन्दनं
यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिर्नमत राक्षसान्तकम् मारुतिर्नमत राक्षसान्तकम्। ॐ श्री हनुमते नमः। इति श्री हनुमतस्तोत्रम्। श्रीरामचन्द्राय नमः। अथ श्री रामाष्टकम्। ॐ भजे विशेषसुन्दरं समस्तपापखण्डनं स्वभक्तचित्तरञ्जनं सदैव राममद्वयं जटाकलापशोभितं समस्तपापनाशनं स्वभक्तभीतिभञ्जनं भजेह राममद्वयम् निजस्वरूपबोधकं कृपाकरं भवापहं समं शिवं निरञ्जनं भजेह राममद्वयं सह प्रपञ्चकल्पितं यनामरूपवास्तवं निराकृतिं निरामयं भजेह राममद्वयं निष्प्रपञ्च निर्विकल्प निर्मलं निरामयं चिदेकरूपसन्ततं भजेह राममद्वयं भवाब्धिपोतरूपकम् अशेषदेहकल्पितं गुणाकरं कृपाकरं भजेह राममद्वयं महासुवाक्यबोधकैर्विराजमानवाक्पदैः परं ब्रह्मव्यापकं भजेह राममद्वयं शिवप्रदं सुखप्रदं भवच्छिदं भ्रमापहं विराजमानदैशिकं भजेह राममद्वयं रामाष्टकं पठति यः सुकरं सुपुण्यं व्यासेन भासितमिदं शृणुते मनुष्यः विद्यां श्रियं विपुलसौख्यमनन्तकीर्तिं सम्प्राप्य देहविलये लभते च मोक्षम्। इति श्री व्यासविरचितं रामाष्टकम्। ॐ श्री भौमाय नमः। अथ श्री मङ्गलकवचम्। ॐ अङ्गारकः शिरो रक्षेन् मुखं वैधरणीसुतः स्रवौ रक्ताम्बरः पातु नेत्रे मे रक्तलोचनः नासां शक्तिधरः पातु मुखं मे रक्तलोचनः भुजौ मे रक्तमाली च हस्तौ शक्तिधरस्तथा वक्षः पातु वराङ्गश्च हृदयं पातु रोहितः कटिं मे ग्रहराजश्च मुखं चैव धरासुतः जानुजङ्घे कुजः पातु पादौ भक्तप्रियः सदा सर्वाण्यन्यानि चाङ्गानि रक्षेन्मे मेषवाहनः य इदं कवचं दिव्यं सर्वशत्रुनिवारणं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदां सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं रोगबन्धविमोक्ष्यं च सत्यमेतन्न संशयः रोगबन्धविमोक्ष्यं च सत्यमेतन्न संशयः। ॐ श्री भौमाय नमः। इति श्री मार्कण्डेयपुराणे मङ्गलकवचस्तोत्रम्। ॐ श्री हनुमते नमः। अथ श्री हनुमतस्तोत्रम्। ॐ गोष्पदीकृतवारीशं
मस्कीकृतराक्षसम् रामायण महामाला रत्नं वन्दे नीलात्मजम् अंजनानन्दनं वीरं जानकी शोकनाशनम् कपीसमक्ष्यहन्तारं वन्दे लङ्काभयङ्करम् महाव्याकरणाम्भोधि मन्थमानसमन्दरम् कवयन्तं रामकीर्त्यां च हनुमन्तमुपास्महे उल्लङ्घ्य सिन्धोः सलिलं सलीलं यः शोकवह्निं जनकात्मजायाः आदाय तेनेव ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहं पारिजाततरुमूलवासिनं भावयामि पवमाननन्दनं यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं वाष्पवारि परिपूर्णलोचनं मारुतिर्नमत राक्षसान्तकम् मारुतिर्नमत राक्षसान्तकम् ॐ श्री हनुमते नमः इति श्री हनुमतस्तोत्रम् श्रीरामचन्द्राय नमः। अथ श्री रामाष्टकम् ॐ भजे विशेषसुन्दरं समस्तपापखण्डनं स्वभक्तचित्तरञ्जनं सदैव राममद्वयं जटाकलापशोभितं समस्तपापनाशनं स्वभक्तभीतिभञ्जनं भजेह राममद्वयं निजस्वरूपबोधकं कृपाकरं भवापहं समं शिवं निरञ्जनं भजेह राममद्वयं सह प्रपञ्चकल्पितं यनामरूपवास्तवं निराकृतिं निरामयं भजेह राममद्वयं निष्प्रपञ्च निर्विकल्प निर्मलं निरामयं चिदेकरूपसन्ततं भजेह राममद्वयं भवाब्धिपोतरूपकम् अशेषदेहकल्पितं गुणाकरं कृपाकरं भजेह राममद्वयं महासुवाक्यबोधकैर्विराजमानवाक्पदैः परं ब्रह्मव्यापकं भजेह राममद्वयं शिवप्रदं सुखप्रदं भवच्छिदं भ्रमापहं विराजमानदैशिकं भजेह राममद्वयं रामाष्टकं पठति यः सुकरं सुपुण्यं व्यासेन भासितमिदं शृणुते मनुष्यः विद्यां श्रियं विपुलसौख्यमनन्तकीर्तिं सम्प्राप्य देहविलये लभते च मोक्षम् इति श्री व्यासविरचितं रामाष्टकम्। ॐ श्री भौमाय नमः। अथ श्री मंगलकवचम्। ॐ अंगारकः शिरो रक्षेन् मुखं वैधरणीसुतः
स्रवौ रक्ताम्बरः पातु नेत्रे मे रक्तलोचनः नासां शक्तिधरः पातु मुखं मे रक्तलोचनः भुजौ मे रक्तमाली च हस्तौ शक्तिधरस्तथा वक्षः पातु वराङ्गश्च हृदयं पातु रोहितः कटिं मे ग्रहराजश्च मुखं चैव धरासुतः जानुजङ्घे कुजः पातु पादौ भक्तप्रियः सदा सर्वाण्यन्यानि चाङ्गानि रक्षेन्मे मेषवाहनः य इदं कवचं दिव्यं सर्वशत्रुनिवारणं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदां सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं रोगबन्धविमोक्ष्यं च सत्यमेतन्न संशयः रोगबन्धविमोक्ष्यं च सत्यमेतन्न संशयः। ॐ श्री भौमाय नमः। इति श्री मार्कण्डेयपुराणे मङ्गलकवचस्तोत्रम्।